श्री आदित्य कवचम्। ओम अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगतिच्छन्दसि घृणरीति बीजम् सूर्येति शक्तिः आदित्येति कीलकम् श्री सूर्य नारायण प्रीत्यर्थे जपे विनियोगः। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यानन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा कृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयम् पातु भानुमान् मध्यम् च पातु सप्ताश्वो नाभिम् पातु नभो मणिः द्वादशात्मा कटिम् पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषाम् पतिः पादो बृहस्सदा पातु मित्रोऽपि शकलम् वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयाति यामम् तम् कच्चिद्वेत् रूपम् प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयाम विवर्जितम् स्तव प्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्द ब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमम् सविता स्वयम् तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात्। उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यानन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा कृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयम् पातु भानुमान् मध्यम् च पातु सप्ताश्वो नाभिम् पातु नभो मणिः द्वादशात्मा कटिम् पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषाम् पतिः पादो बृहस्सदा पातु मित्रोऽपि शकलम् वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयाति यामम् तम् कच्चिद्वेत् रूपम् प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयाम विवर्जितम् स्तव प्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्द ब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमम् सविता स्वयम् तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात्।
उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यानन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा कृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयम् पातु भानुमान् मध्यम् च पातु सप्ताश्वो नाभिम् पातु नभो मणिः द्वादशात्मा कटिम् पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषाम् पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलम् वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामम् तम् कच्चिद्वेत् रूपम् प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयाम विवर्जितम् स्तव प्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्द ब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमम् सविता स्वयम् तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यानन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा कृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयम् पातु भानुमान् मध्यम् च पातु सप्ताश्वो नाभिम् पातु नभो मणिः द्वादशात्मा कटिम् पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषाम् पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलम् वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामम् तम् कच्चिद्वेत् रूपम् प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयाम विवर्जितम् स्तव प्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्द ब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमम् सविता स्वयम् तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यानन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा कृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु
श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कण्ठं पातु विभावशुः, स्कन्दो गृहपतिः पातु, भुजो पातु प्रभाकरः, अहस्करः पातु हस्तो, हृदयं पातु भानुमान्, मध्यं च पातु सप्ताश्वो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सक्रिणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जङ्गे पातु च मार्तण्डो, गलः पातु तविषां पतिः, पादो बृहस्सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मक स्वामिन् नारायण जगत्पते, अयाति यामं तं कच्चिद्वेद, रूपं प्रभाकरः, साक्षादेदमयो देवो, रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय, दण्डवत् प्रणमन् भुवि, कृताञ्जलिपुटो भूत्वा, सूर्यस्याग्रे स्थितस्तदा, वेदमूर्तिर्महाभागो, ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं, यातयाम विवर्जितं, स्तव प्रधानं शुक्लाख्यं, वेदरूपमनामयं, शब्द ब्रह्ममयं वेदं, सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश, प्रथमं सविता स्वयं, तेन प्रथमदत्तेन, वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्कृत्यो भवत्तदा, ऋगादि सकलान् वेदान्, ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं, पवित्रं पापनाशनं, यः पठे शृणुयाद्यापि, सर्वपापे प्रमुच्यते, वेदार्थ ज्ञान सम्पन्नः, सूर्यलोकमवाप्नुयात्, उदयाचलमागत्य, वेदरूपमनामयं, तुष्टावपरया भक्त्या, वालखिल्यादिभिर्वृतं, देवासुरः सदा वन्द्यं, ग्रहस्य परिवेष्टितं, ध्यानन् स्तुवन् पठन्नाम, यः सूर्यकवचं सदा, कृणिः पातु शिरोदेशं, सूर्यः फालं च पातु मे, आदित्यो लोचने पातु, श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कण्ठं पातु विभावशुः, स्कन्दो गृहपतिः पातु, भुजो पातु प्रभाकरः, अहस्करः पातु हस्तो, हृदयं पातु भानुमान्, मध्यं च पातु सप्ताश्वो, नाभिं पातु नभो मणिः, द्वादशात्मा कटिं पातु, सविता पातु सक्रिणी, उरु पातु सुरश्रेष्ठो, जानुनी पातु भास्करः, जङ्गे पातु च मार्तण्डो, गलः पातु तविषां पतिः, पादो बृहस्सदा पातु, मित्रोऽपि सकलं वपुः, वेदत्रयात्मक स्वामिन् नारायण जगत्पते, अयाति यामं तं कच्चिद्वेद, रूपं प्रभाकरः, साक्षादेदमयो देवो, रथारूढः समागतः, तं दृष्ट्वा सहसोत्थाय, दण्डवत् प्रणमन् भुवि, कृताञ्जलिपुटो भूत्वा, सूर्यस्याग्रे स्थितस्तदा, वेदमूर्तिर्महाभागो, ज्ञानदृष्टिर्विचार्य च, ब्रह्मणा स्थापितं पूर्वं, यातयाम विवर्जितं, स्तव प्रधानं शुक्लाख्यं, वेदरूपमनामयं, शब्द ब्रह्ममयं वेदं, सत्कर्म ब्रह्मवाचकं, मुनिमध्यापयामाश, प्रथमं सविता स्वयं, तेन प्रथमदत्तेन, वेदेन परमेश्वरः, याज्ञवल्क्यो मुनिश्रेष्ठः, कृत्कृत्यो भवत्तदा, ऋगादि सकलान् वेदान्, ज्ञातवान् सूर्यसन्निधो, इदं प्रोक्तं महापुण्यं, पवित्रं पापनाशनं, यः पठे शृणुयाद्यापि, सर्वपापे प्रमुच्यते, वेदार्थ ज्ञान सम्पन्नः, सूर्यलोकमवाप्नुयात्, उदयाचलमागत्य, वेदरूपमनामयं, तुष्टावपरया भक्त्या, वालखिल्यादिभिर्वृतं, देवासुरः सदा वन्द्यं, ग्रहस्य परिवेष्टितं, ध्यानन् स्तुवन् पठन्नाम, यः सूर्यकवचं सदा, कृणिः पातु शिरोदेशं, सूर्यः फालं च पातु मे, आदित्यो लोचने पातु, श्रुति पातु प्रभाकरः, घ्राणं पातु सदा भानुः, अर्कः पातु मुखं तथा, जिह्वां पातु जगन्नाथः, कण्ठं पातु विभावशुः, स्कन्दो गृहपतिः पातु, भुजो पातु प्रभाकरः, अहस्करः पातु हस्तो, हृदयं पातु भानुमान्,
मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषां पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामं तं कच्चिद्वेद रूपं प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यानं स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषां पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामं तं कच्चिद्वेद रूपं प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यानं स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषां पतिः पादो बृहस्सदा पातु मित्रोऽपि सकलं वपुः
वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामं तं कच्चिद्वेत् रूपं प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यानं स्तुवन् पठन्नाम यः सूर्यकवचं सदा कृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावशुः स्कन्दो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताश्वो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलः पातु तविषां पतिः पादो बृहस्सदा पातु मित्रोऽपि शकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयाति यामं तं कच्चिद्वेत् रूपं प्रभाकरः साक्षादेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितः सदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तव प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्द ब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठः कृत्कृत्यो भवत्तदा ऋगादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठे शृणुयाद्यापि सर्वपापे प्रमुच्यते वेदार्थ ज्ञान सम्पन्नः सूर्यलोकमवाप्नुयात् इति श्री आदित्यकवचं सम्पूर्णम्।